श्रीमद् भागवते तृतीय स्कंधे अथ द्वाविंशोऽध्यायः मैत्रेय उवाच एवमाविष्कृता शेष गुणकर्मोदयो मुनिं सव्रीडैव तं सम्राड् उपारतमुवाचः मनुरुवाच ब्रह्मा सृजत्स्वमुखतो युष्मानात्मपरीप्सया छन्दोमयस्तपो विद्यायोगयुक्तानलं पटान् तत्राणायासृजच्छास्मान् दोसहस्रात् सहस्रपात् हृदयं तस्य हि ब्रह्म क्षत्रमङ्गं प्रचक्षते अतो ह्यन्योन्यमात्मानं ब्रह्म क्षत्रं च रक्षतः रक्षति स्वाव्ययो देवः स यः सदसदात्मकः तव सन्दर्शनादेवच्छिन्ना मे सर्वसंशयाः यत् स्वयं भगवान् प्रीत्या धर्ममाहरिरक्षिषोः दिष्ट्या मे भगवान् दृष्टो दुर्दर्शो यो कृतात्मनां दिष्ट्या पादरजस्पृष्टं शिष्णा मे भवतः शिवम् दिष्ट्या त्वयानुशिष्टोऽहं कृतश्चानुग्रहो महान् अपावृतैः कर्णरन्ध्रैः जुष्टा दिष्ट्योशतीर्गिरः स भवान् दुहितृस्नेह परिक्लिष्टात्मनो मम श्रोतुमर्हसि दीनस्य श्रावितं कृपया मुने प्रियव्रतोत्तानपदोः स्वसेयं दुहिता मम अन्विच्छति पतिं युक्तं वयःशीलगुणादिभिः यदा तु भवतः शीलश्रुतरूपवयो गुणान् अशृण्णो नारदादेशात्त्वय्यासीत् कृतनिश्चया तत्प्रतीच्छ द्विजाग्रे मां श्रद्धयोपहृतां मया सर्वात्मनानुरूपां ते गृहमेदिषु कर्मसु उद्यतस्य हि कामस्य प्रतिबाधो नशस्यते अपि निर्मुक्तसङ्गस्य कामरक्तस्य किं पुनः य उद्यतमनादृत्य कीनाशमभियाचते क्षीयते तद्यशस्वी तं मानश्चावज्ञया हतः अहं त्वाश्रणवं विद्वन् विवाहार्थं समुद्यतम् अतस्त्वमुपकुर्वाणः प्रत्तां प्रतिगृहाण मे ऋषिरुवाच बाणमुद्वोढुकामोऽहम् अप्रत्ता च तवात्मजा आवयोरनुरूपोऽसौ आद्यो वैवाहिको विधिः कामः स भूयान्नरदेवतेस्याः पुत्र्या समां नाय विधौ प्रतीतः क एव ते तनयां नाद्रियेत स्वयैव कान्त्या क्षिपतीमिव श्रियं यां हर्म्यपृष्टे क्वणदङ्घ्रिशोभां विक्रीडतीं कन्दुकविह्वलाक्षीं विश्वावसुर्न्यपतत्स्वाद्विमानाद् विलोक्य सम्मोहविमूढचेताः तां प्रार्थयन्तीं ललनाललामम् असेवितश्रीचरणैरदृष्टां वत्सां मनोरुच्चपदस्वसारं को नानुमन्येत बुधोभियातां अतो भजिष्ये समयेन साध्वीं यावत्तेजो बिभ्रूयादात्मनो मे अतो धर्मान् पारमहंस्य मुख्यान् शुक्लप्रोक्तान् बहुमन्ये विहिंस्रान् यतो भवद्विश्वमिदं विचित्रं संस्थास्यते यत्र च वावतिष्ठते प्रजापतीनां पतिरेष मह्यं परं प्रमाणं भगवानन्तः मैत्रेय उवाच स उग्रधन्वन्यदेवा बभाषे आसीचतूष्णीमरविन्दनाभं धियोपगृह्णन् स्मितशोभितेन मुखेन चेतो लुलुभे देवहूत्याः सोऽनुज्ञात्वा व्यवसितं महिष्या दुहितुस्फुटं तस्मै गुणगणाढ्याय ददौ तुल्यां प्रहर्षितः शतरूपा महाराज्ञी पारिबर्हान् महाधनान्
dampatyo paryadat pritya bhushavasa parichchadan prattam duhidaram samrat sadrikshaya gatavyathaka upaguhya cha bahubhyam autkantyonmatitashayah ashaktuvam stadviraham munjan bashpakalam muhuhu asinjadam bhavatseti netro dairduhitushikhaha amantratam univaram anujnata sahanugah prataste rathamaruhya sabhadya swapuram nripah ubhayo rishikulyayah sarasvatya surodhasoho rishinam upashantanam pashyannashrama sampadah tamayantam abhipretya brahmavartat prajapatim gita samsuti vaditrehi pratyudiyu prahashidah barhishmati namapuri sarvasampat samanvita nyapatan yatra romani yajnasyangam vidhunvatak kushakashastaye vasan shashvatharitavarchasah rishayo yai parabhavya yajnagnan yajnamijhire kushakashamayam barhihi astirya bhagavan manuhu ayajat yajnapurusham labdhasthanam yato bhuvam barhishmadim nama vibhuhu yam nirvishya samavasate tasyam pravishto bhavanam tapatraya vinashanam sabhagya saprajakaman bubhujenya virodhatah sangiyamana satkirtihi sastribhisuragayakaihi pratyusheshvanubaddhena hridashrinvan hare kathah nishnatam yogamayasu munim swayambhuvam manum yada bramshayitum bhogah nashekur bhagavatparam ayatayamastasyasan yamaswantarayapanah shrinvato dhyayato vishnoho purvato bruvatakathah sayevam swantaram ninye yuganameka saptatim vasudeva prasangena paribhutagaditrayah sharira manasa divyah vayase ye cha manushah bhautikascha katham kleshah badhante hari samshrayam yapristo muni biprakh dharmanana vidan chuban nrinam varnashramanam cha sarvabhuta hitas sada etatta adirajasya manoscharitam adbhutam varnitam varnaniyasya tadapatyodayam shrunu iti shrimad bhagavate mahapurane paramahamsyam samhitayam tritiya skande dvavimshodhyayah.